श्रीकृष्णाष्टोत्तरशतनामस्तोत्रम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात्तचक्रासि गदाशङ्खाद्युदायुधः देवकीनन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतनाजीवितहरः शकटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्दविग्रहः नवनीतविलिप्ताङ्गो नवनीतनटो नघः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडशस्त्रीसहस्रेशस्त्रिभङ्गी मधुराकृतिः शुकवागमृताब्धीन्दुर्गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः तृणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेत्ता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यः समप्रभः इळापतिः परं ज्योतिर्यादवेन्द्रो यदूद्वहः वनमाली पीतवासाः पारिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः कामज्जनकः कञ्जलोचनः मधुहा मथुरानाथो द्वारकानायको बली वृन्दावनान्तः सञ्चारी तुलसीदामभूषणः स्यमन्तकमणेर्हर्ता नरनारायणात्मकः कुब्जाकृष्णाम्बरधरो मायी परमपूरुषः मुष्टिकासुरचाणूरमल्लयुद्धविशारदः संसारवैरी कंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णा व्यसनकर्षकः शिशुपालः शिरश्छेत्ता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिरव्यक्तो गीतामृतमहोदधिः कालीयफणिमाणिक्यरञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडासमासक्तगोपीवस्त्रापहारकः पुण्यश्लोकस्तीर्थपादो वेदवेद्यो दयानिधिः
सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नाम्नामष्टोत्तरं शतम् कृष्णनामामृतम् नाम परमानन्ददायकम् अत्युपद्रवदोषघ्नम् परमायुष्यवर्धनम्। श्रीकृष्णद्वादशनामस्तोत्रम्। श्रीकृष्ण उवाच किं ते नाम सहस्रेण विज्ञातेन तवार्जुन तानि नामानि विज्ञाय नरः पापैः प्रमुच्यते। प्रथमे तु हरिं विद्यात् द्वितीयं केशवं तथा तृतीयं पद्मनाभं च चतुर्थं वामनं स्मरेत् पंचमं वेदगर्भं च षष्ठं च मधुसूदनम् सप्तमं वासुदेवं च वराहं चाष्टमं तथा नवमं पुण्डरीकाक्षं दशमं हि जनार्दनम् कृष्णमेकादशं विद्यात् द्वादशं श्रीधरं तथा द्वादशैतानि नामानि विष्णुप्रोक्तान्यनेकशः सायं प्रातः पठेन्नित्यम् तस्य पुण्यफलं शृणु चान्द्रायणः सहस्राणि कन्यादानशतानि च अश्वमेधसहस्राणि फलं प्राप्नोत्यसंशयः अमायां पौर्णमास्यां च द्वादश्यां तु विशेषतः प्रातःकाले पठेन्नित्यम् सर्वपापैः प्रमुच्यते। श्रीकृष्णमङ्गलाशासनम्। गीतोपनिषदाचार्ये मम यामुनदेशिके यतीन्द्रे चागमान्तार्ये भक्तिर्भद्राय वर्धताम् सच्चिष्याद्युपदेश्याय देहात्मभ्रमघातिने आदिष्टकर्मयोगाय गीताचार्याय मङ्गलम् उक्तसर्वात्मसाम्याय जीवयोगविधायिने साक्षिणे ज्ञानिने श्रेष्ठक्रियावेद्याय मङ्गलम् साङ्गभक्तिसमादेष्ट्रे निस्सीमगुणभूतये सचक्षुर्दानदक्षाय क्रमोपास्याय मङ्गलम् गीतक्षेत्रज्ञतत्त्वाय त्रिगुणद्रव्यवादिने चेतनाचेतनेशाय शास्त्रवेद्याय मङ्गलम् त्रेधा विभक्तधर्माय सारोपाय प्रदर्शिने भक्तिप्रपत्तिलभ्याय गीताचार्याय मङ्गलम् नारायणेन मुनिना कृतम् गीतार्यमङ्गलम् आशास्ते नुदिनं सोऽपि भवेन्मङ्गलभाजनम्। श्रीकृष्णाष्टकम्। वसुदेवसुतं देवं कंसचाणूरमर्दनम् देवकी परमानन्दम् कृष्णं वन्दे जगद्गुरुम् अतसी पुष्पसङ्काशम् हारनूपुरशोभितम् रत्नकङ्कणकेयूरम् कृष्णं वन्दे जगद्गुरुम् कुटिलालकसंयुक्तम् पूर्णचन्द्रनिभाननम् विलसत्कुण्डलधरम् कृष्णं वन्दे जगद्गुरुम् मन्दारगन्धसंयुक्तम् चारुहासं चतुर्भुजम् बर्हि पिञ्छावचूडाङ्गम् कृष्णं वन्दे जगद्गुरुम् उत्फुल्लपद्मपत्राक्षम् नीलजीमूतसन्निभम् यादवानां शिरोरत्नम्
कृष्णम् वन्दे जगद्गुरुम् रुक्मिणीकेळिसंयुक्तम् पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धम् कृष्णम् वन्दे जगद्गुरुम् गोपिकानाम् कुचद्वन्द्व कुङ्कुमाङ्कितवक्षसम् श्रीनिकेतम् महेश्वासम् कृष्णम् वन्दे जगद्गुरुम् श्रीवत्साङ्कम् महोरस्कम् वनमाला विराजितम् शङ्खचक्रधरम् देवम् कृष्णम् वन्दे जगद्गुरुम् कृष्णाष्टकमिदम् पुण्यम् प्रातरुत्थाय यः पठेत् कोटिजन्म कृतम् पापम् स्मरणेन विनश्यति। श्रीकृष्णस्तुतिः। नमस्ये पुरुषम् त्वाद्यम् ईश्वरम् प्रकृतेः परम् अलक्ष्यम् सर्वभूतानाम् अन्तर्बहिरवस्थितम् मायाजवनिकाच्छन्नम् अज्ञाधोक्षजमव्ययम् न लक्ष्यसे मूढदृशाः नटो नाट्यधरो यथा तथा परमहंसानाम् मुनीनाम् अमलात्मनाम् भक्तियोगविधानार्थम् कथम् पश्येमहि स्त्रियः कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पङ्कजनाभाय नमः पङ्कजमालिने नमः पङ्कजनेत्राय नमस्ते पङ्कजाङ्घ्रये यथा ऋषिकेशखलेन देवकी कंसेन रुद्धाति चिरम् शुचार्पिता विमोचिताहम् च सहात्मजा विभो त्वयैव नाथेन मुहुर्विपद्गणात् विषान्महाग्नेः पुरुषाददर्शनात् असत्सभाया वनवासकृच्छ्रतः मृधे मृधेनेकमहारथास्त्रतो द्रौण्यस्त्रतश्चास्म हरेभिरक्षिताः विपदः सन्तु नः शाश्वत् तत्र तत्र जगद्गुरो भवतो दर्शनम् यत्स्यात् अपुनर्भवदर्शनम् जन्मैश्वर्यश्रुतश्रीभिः एधमानमतः पुमान् नैवार्हत्यभिदातुम् वै त्वाम् अकिञ्चन गोचरम् नमो किञ्चन वित्ताय निवृत्तगुणवृत्तये आत्मा रामाय शान्ताय कैवल्यपतये नमः। मन्ये त्वाम् कालमीशानम् अनादिनिधनम् विभुम् समञ्चरन्तम् सर्वत्र भूतानाम् यन्मितः कलिः न वेद कश्चित् भगवंश्चिकीर्षितम् तवेहमानस्य नृणाम् विडम्बनम् न यस्य कश्चित् दयितोऽस्ति कर्हिचित् द्वेष्यश्च यस्मिन् विषमामतिर्नृणाम् जन्म कर्म च विश्वात्मन् अजस्या कर्तुरात्मनः तिर्यङ् यादस्सु तदत्यन्तविडम्बनम् गोप्याददे त्वयि कृतागसि दाम तावत् याते दशाश्रुकलिलाञ्जनसम्भ्रमाक्षम् वक्त्रम् निनीय भयभावनया स्थितस्य सा माम् विमोहयति भीरपि यद्विभेति केचिदाहुरजम् जातम् पुण्यश्लोकस्य कीर्तये यतोः प्रियस्यान्ववाये मलयस्येव चन्दनम् अपरे वसुदेवस्य देवक्याम् याचितोऽभ्यगात्
अजस्त्वमस्य क्षेमाय वधाय च सुरद्विषाम् भारावतारणायान्ये भुवो नाव इवो दधौ सीदन्त्या भूरिभारेण जातो ह्यात्मभुवार्थितः भवेस्मिन् क्लिश्यमानानाम् अविद्याकामकर्मभिः श्रवणस्मरणार्हाणि करिष्यन्निति केचन शृण्वन्ति गायन्ति गृणन्त्यभीक्ष्णशः स्मरन्ति नन्दन्ति तवेहितम् जनाः त एव पश्यन्त्यचिरेण तावकम् भवप्रवाहो परमम् पदाम्बुजम् अप्यद्यनस्त्वम् स्वकृते हितः प्रभो जिहाससि स्वित्सुहृदोऽनुजीविनः येषाम् न चान्यद्भवतः पदाम्बुजात् परायणम् राजसुयोजिताम् हसाम् केवयम् नामरूपाभ्याम् यदुभिः सह पाण्डवाः भवतो दर्शनम् यर्हि ऋषिकाणामिवेशितुः नेयम् शोभिष्यते तत्र यथेदानीम् गदाधर त्वत्पदैरङ्किता भाति स्वलक्षणविलक्षितैः इमे जनपदाः स्वृद्धाः सुपक्वौषधिविरुधः वनाद्रिनद्युदन्वन्तो ह्येधन्ते तव वीक्षितैः अथ विश्वेश विश्वात्मन् विश्वमूर्ते स्वकेषु मे स्नेहपाशमिमम् छिन्धि दृढम् पाण्डुषु वृष्णिषु त्वयि मेनन्यविषया मतिर्मधुपते सकृत् रतिमुद्वहता दग्धा गङ्गे बोघमुदन्वती श्रीकृष्ण कृष्ण सखवृष्ट्र्यषभावनिधृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते श्रीकृष्ण कृष्ण सखवृष्ट्र्यषभावनिधृक् राजन्यवंशदहनानपवर्गवीर्य गोविन्द गोद्विजसुरार्तिहरावतार योगेश्वराखिल गुरो भगवन्नमस्ते।